ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम राणी लक्ष्मीनरसिंहशास्त्री इति। अहं तिरुपतिस्थराष्ट्रीयसंस्कृतविद्यापीठे व्याकरणविभागे आचार्यरूपेण कार्यं कुर्वन् अस्मि। अहमिदानीं महाभाष्ये तृतीये आह्निके वृद्धिरादैसूत्रविषये एतत् सूत्रं संज्ञासूत्रं भवति वा न वा इत्यत्र महाभाष्यकारेण ये विचाराः कृताः तान् अहम् अत्र क्रमरूपेण प्रस्तोतुमिच्छामि। तत्र एते अंशाः अत्र निरूपिताः वर्तन्ते भाष्यकारेण। संज्ञाधिकारः कर्तव्यो वा न वा इति अयं प्रथमः अंशः। एवम् इतरथा ह्यसम्प्रत्ययो यथा लोके इति वार्तिकं स्वीकृत्य भाष्यकारेण विचारः कृतः। एवं संज्ञा संज्ञसन्देहश्च इति वार्तिकस्य विवरणं भाष्यकारेण दत्तम्। एवम् आचार्याचारात् संज्ञासिद्धिः इति वार्तिकं यथा लौकिकवैदिकेषु एवं यस्य वार्तिकस्यापि विवरणं भाष्यकारेण क्रमशः दत्तमस्ति। एवम् अनाकृतिः लिङ्गेन वा इति वार्तिकविवरणं वृद्धिशब्दस्य मङ्गलत्वसाधनम्। एवं वृद्धिशब्दस्य संज्ञात्वसाधने आदेशशब्दस्य संज्ञत्वसाधने च बहुयुक्तिप्रदर्शनम् अथ संज्ञा इति संज्ञाधिकारे दोषप्रदर्शनम् इत्येते अंशाः अत्र भाष्यकारेण क्रमरूपेण निरूपिताः वर्तन्ते। पूर्वस्मिन् विचारे भाष्यकारेण कुत्वं कस्मान्न भवति इत्याशङ्क्य तत्र पदसंज्ञायाः अभावात् कुत्वं नास्ति इत्युक्त्वा संहितापाठे तावत् पुनः वृद्धिरादैजदेङ्गुणः इति अत्र जस्त्वं दृश्यते, पदत्वाभावे कथं जस्त्वं भवति इति विचार्य उभयसंज्ञान्यपि छन्दांसि भवन्ति इति एतेषां सूत्राणां छन्दोमयत्वात् पदसंज्ञापि भवति भसंज्ञापि भवति। केवलसूत्राणां पठनसमये तावत् पृथक् पृथक् रूपेण वृद्धिरादैच् अदेङ्गुणः इत्यावन् रूपेण पठनसमये कुत्वाभावः। एवं संहितापाठसमये वृद्धिरादैजदेङ्गुणः इत्यत्र जस्त्वं पदत्वात् सिद्ध्यति। एवमेव अत्र तद्भावित अतद्भावितपक्षयोः कः पक्षः स्वीकरणीयः नाम वृद्धिरित्येवं विहिताः ये आकार ऐकार औकाराः तेषां ग्रहणं कर्तव्यं वा अथवा स्वतःसिद्धाः ये आकार ऐकार औकाराः तेषां वृद्धिशब्दाः वृद्धिसंज्ञा भवति वा इति एतत् अंशद्वयं पूर्वस्मिन् पाठे भाष्यकारेण निरूपितं वर्तते। प्रकृते एतत् सूत्रं संज्ञासूत्रम् इति कथं वा निर्धारयितुं शक्यते इति विषये विचारः भाष्यकारेण एवं कृतः वर्तते। तत् क्रमशः तत्र वार्तिकानि यानि वर्तन्ते तानि वार्तिकानि स्वीकृत्य इदानीं मया क्रमशः निरूप्यते। तत्र प्रथमतः अनेन सूत्रेण किं विधीयते इति चेत् अनेन सूत्रेण वृद्धिसंज्ञा विधीयते इति तु ज्ञातमेव अस्माभिः। आकार ऐकार औकाराणां वृद्धिसंज्ञा विधीयते इति गुरुमुखतः अस्माभिः प्रथमतः एव ज्ञायते। किन्तु एतत् सूत्रं षड्विधसूत्रेषु संज्ञासूत्रमिति कथं निर्धारयितुं शक्यते। अतः एतत् सूत्रं संज्ञासूत्रमिति निश्चयरूपेण ज्ञातुम् अथ संज्ञा इत्येवम् अधिकारसूत्रं कृत्वा वृद्ध्यादयः शब्दाः पठितव्याः इत्याशयेन भाष्यकारः वार्तिकाचार्यस्य वार्तिकं प्रथमतः निरूपयति। तत्र सूत्राणि षड्विधानि वर्तन्ते इति पूर्वं निर्दिष्टं। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति। एवञ्च पाणिनीयशास्त्रे सूत्राणि षोडा विभक्तानि। संज्ञाशास्त्राणि, परिभाषाशास्त्राणि, विधिशास्त्राणि, नियमशास्त्राणि, अतिदेशशास्त्राणि, अधिकारशास्त्राणि इति। एवञ्च एतेषु षट्सु षड्विधेषु सूत्रेषु वृद्धिरादैः सूत्रं कीदृशं सूत्रं भवति। यद्यपि आचार्यः प्रथमतः निरूपयति वृद्धिरादैः सूत्रस्य पाठनसमये
आकार ऐकार औकाराणां वृद्धिसंज्ञा प्रवर्तते एतेषां वर्णानां वृद्धिसंज्ञा भवति इति यद्यपि आचार्यः प्रथममेव निरूपयति तथापि भाष्यकारः तावत् तत्र सूत्रस्य निरूपण व्याख्यानसमये भाष्यकारस्य एतत् कार्यं भवति एतत् कीदृशं सूत्रं भवति इति अतः षड्विधसूत्रेषु संज्ञासूत्रमिति कथं निर्धारयितुं शक्यते यतः एतत् सूत्रं संज्ञासूत्रमिति निश्चयरूपेण ज्ञातुम् अथ संज्ञा इत्येवम् अधिकारसूत्रं कृत्वा वृद्ध्यादयः शब्दाः पठितव्याः इत्याशयेन भाष्यकारः वार्तिकाचार्यस्य वार्तिकं प्रथमतः निरूपयति संज्ञाधिकारः संज्ञा सम्प्रत्ययार्थः इति अस्यार्थः अथ संज्ञा इत्येवं प्रकृत्य वृद्ध्यादिशब्दाः पठितव्याः किं प्रयोजनम् इति चेत् संज्ञा सम्प्रत्ययार्थः वृद्ध्यादयः संज्ञात्वेन यथा प्रतीयेरन् तथा संज्ञाधिकारः कर्तव्यः इति यदि अथ संज्ञा इति प्रथमतः नोच्यते चेत् एतत् कीदृशं वा सूत्रं भवति सन्देहो जायते अतः एतेषां वर्णानां वृद्धिसंज्ञा भवति इति निश्चयरूपेण ज्ञातुं तत्र प्रथमतः अथ संज्ञा इति उक्त्वा अनन्तरं वृद्धिसंज्ञा पठनीयः तर्हि किं भवति ये पाठकाः ये छात्राः वर्तन्ते तेषां प्रथमतः इतः परं संज्ञाः उच्यन्ते अथवा वक्ष्यमाणं सूत्रं संज्ञासूत्रं भवति अनेन सूत्रेण काचित् संज्ञा केषाञ्चित् वर्णानां विधीयते इत्येवं रूपेण निर्णयः भवति अतः अथ संज्ञा इति प्रकृत्या वृद्धिरादेचिति उच्यते चेत् वृद्धिशब्दः संज्ञावाचकः आकार ऐकार औकाराः आदैच शब्देन ग्राह्याः एतेषां वर्णानां वृद्धिः इति संज्ञा भवति इति निश्चयरूपेण ज्ञातुं प्रभवन्ति अतः संज्ञाधिकारः संज्ञा सम्प्रत्ययार्थः वृद्ध्यादयः संज्ञात्वेन यथा प्रतीयेरन् तथा संज्ञाधिकारः कर्तव्यः इति तत्र वार्तिकाचार्यस्य वार्तिकं निरूपितवान् भवतु संज्ञाधिकारः न क्रियते चेत् को दोषः अथ संज्ञा इति न क्रियते चेत् तर्हि का हानिः विचारसमये तावत् अवश्यम् अत्र एतत् सूत्रं संज्ञासूत्रमिति वक्तव्यं भवति यदि तथा नोच्यते चेत् तर्हि इतरथा ह्यसम्प्रत्ययः यथा लोके इति वार्तिकम् आरब्धम् अतः अक्रियमाणे संज्ञाधिकारे वृद्ध्यादीनां संज्ञा इत्येषः सम्प्रत्ययः न स्यात् सम्प्रत्ययः नाम ज्ञानं न भविष्यति तथा च बहूनि सूत्राणि अनर्थकानि स्युः यद्यपि लोके तावत् मातापितृभ्यां संज्ञादिकं क्रियते तेषां व्यवहारात् अन्यैः ज्ञायते किन्तु शास्त्रे तावत् अथ संज्ञा इति संज्ञाधिकारः न क्रियते चेत् तर्हि बहूनि सूत्राणि अनर्थकानि स्युः लोकेपि अर्थवन्ति च अनर्थकानि च वाक्यानि दृश्यन्ते बहुविधानि वाक्यानि अस्माभिः प्रयुज्यन्ते व्यवहारार्थं तत्र यथा कश्चित् गुरुः कञ्चित् छात्रं वदति देवदत्तगामभ्याज शुक्लां दण्डेन इति तत्र अत्र पदानि अर्थवन्ति देवदत्ता इति सम्बोधनवाचकं पदं गाम् इति गोशब्दस्य कर्मवाचक द्वितीयान्तं भवति अभ्याज इति क्रिया भवति शुक्लाम् इति गोः विशेषणं भवति दण्डेन इति साधनं भवति एवञ्च हे देवदत्ता शुक्लां गां दण्डेन अभ्याज आनय इति एतद् वाक्यं श्रुत्वा यः छात्रः वर्तते गुरुणा अनेन अभिप्रायेण एतद् वाक्यं प्रयुक्तम् अतः मया एतद् कार्यं कर्तव्यं भवति इत्येवं रूपेण अर्थवतां पदानां समुदायेन सः तस्य अर्थबोधः भवति एतानि सर्वाणि पदानि अर्थवन्ति भवन्ति इति हेतोः सः गोः आनयनरूपक्रियायां कर्मणि प्रवृत्तः भवति अत्र पदानि सर्वाण्यपि अर्थवन्ति वर्तन्ते एवञ्च पदसमुदायः वाक्यमपि अर्थवत् भवति एवम् अनर्थकान्यपि कानिचित् पदानि पदसमुदायः अनर्थकः अपि वर्तते यद्यपि पदानि सर्वाण्यपि अर्थवन्ति भवन्ति भाष्यकारः एव एकत्र अर्थवत् सूत्रे एकं
उदाहरणं प्रदर्शितवान्। दशदाडिमानि षडपूपाः कुण्डम् अजाजिनं पललपिण्डः अधरोरुकम् एतत्कुमार्याः स्फय्यकृतस्य पिता प्रतिशीनः इत्यावन् रूपेण तत्र भाष्यकारेण एकं वाक्यं प्रयुक्तम्। अत्र यानि यानि पदानि वर्तन्ते तानि सर्वाणि पदानि अर्थवन्ति भवन्ति। दश दाडिमानि दाडिमफलानि कति वर्तन्ते इति चेत् 10 वर्तन्ते। दश दाडिमानि षडपूपाः अपूपः भक्षणयोग्यः पदार्थः सः ते कति वर्तन्ते षडपूपाः। एवं कुण्डं घटस्य भागः घटः वा अजाजिनम् अजस्य अजिनं चर्म पललपिण्डः मांसखण्डः अधरोरुकम् एतत् कुमार्याः ऊरुकं नाम वस्त्रं भवति अधरोरुकं नाम अन्तः ध्रियमाणं वस्त्रं भवति एतत् कुमार्याः अधरोरुकम् अन्तः ध्रियमाणं वस्त्रं स्फय्यकृतस्य पिता प्रतिशीनः प्रतिशीनः नाम अत्यन्तं कृशः स्फय्यकृतः इति कश्चित् छात्रः तस्य पिता अत्यन्तं प्रतिशीनः नाम अत्यन्तं दुर्बलः कृशः वर्तते इति अत्र यानि यानि पदानि वर्तन्ते तानि सर्वाणि पदान्यपि अर्थवन्त्येव किन्तु पदसमुदायः यद् वाक्यं वर्तते तेन वाक्येन कः विषयः प्रतिपाद्यते इति अस्माभिः ज्ञातुम् अशक्यः भवति। एवञ्च वाक्यं तावत् निरर्थकं भवति किन्तु वाक्ये विद्यमानपदानि तावत् नितराम् अर्थवन्ति भवन्ति। एवञ्च अत्र पदानि अर्थवन्ति चेदपि पदसमुदाये वाक्ये पदार्थानां समन्वयाभावात् अनर्थक्यं भवति। तथा व्याकरणेपि कानिचित् सूत्राणि अर्थवन्ति कानिचित् अनर्थकानि च स्युः। अथ संज्ञा इत्यधिकारस्थापनेन एतेषां सूत्राणां संज्ञात्वं कल्प्यते इति संज्ञाधिकारः आवश्यक एव। एवञ्च वृद्धिरादेः सूत्रस्य प्रारम्भे तत्र अथ संज्ञा इति उच्यते चेत् तर्हि एतत् सूत्रं संज्ञाविधायकं शास्त्रम् इति अस्माकं बोधः भवति। नो चेत् किं भवति यथा लोके अर्थवन्ति अनर्थकानि पदानि दृश्यन्ते तद्वदत्रापि एतत् कदाचित् अनर्थकं भवति वा इति सन्देहः स्यात्। तादृशसन्देहवारणार्थम् अत्र अथ संज्ञा इत्युच्यते चेत् एतत् सूत्रं षड्विधसूत्रेषु संज्ञासूत्रं भवति इति निर्णयः अस्माकं भविष्यति। किञ्च संज्ञा संज्ञसन्देहश्च इति तृतीयं वार्तिकम्। पुनः शंका जायते क्रियमाणेऽपि संज्ञाधिकारे संज्ञा संज्ञिनोः विषये सन्देहवारणार्थम् अयं संज्ञावाचकः अयं संज्ञिवाचकः इति अवश्यं वक्तव्यमेव। सूत्रे विद्यमानयोः उभयोः एवञ्च सूत्रे विद्यमानयोः उभयोः पदयोः प्रथमान्तत्वात् सन्देहो जायते। किं वृद्धिशब्दः संज्ञा आदैच संज्ञिनः उत आदैचः संज्ञा वृद्धिशब्दः संज्ञेति। एवञ्च अथ संज्ञा इति प्रारम्भे कृतेपि वृद्धिः इति पदं प्रथमान्तं भवति एवम् आदैच इति शब्दः अपि प्रथमान्तं भवति इति कृत्वा इदानीम् अथ संज्ञा इति अयं संज्ञाधिकारः कुत्र अन्वयति किं वृद्धिशब्दविषये वा उत आदैच इति शब्दविषये वा। आदैच शब्दस्य वृद्धिसंज्ञा विधीयते वा अथवा वृद्धिः इति शब्दः संज्ञावाचकः भवति वा आदैच शब्दः संज्ञावाचको वा वृद्धिशब्दः संज्ञावाचको वा इति निर्णयः नैव जायते। एवञ्च एतावत्पर्यन्तम् अथ संज्ञा इत्येवं प्रकृत्या संज्ञाधिकारः कर्तव्यः इति न क्रियते चेत् यतर्थाह्य संप्रत्ययो यथा लोके इति दोषणम् अभिधाय क्रियमाणेऽपि संज्ञाधिकारे पुनः सन्देह एव येति संज्ञा संज्ञसन्देहश्च इति वार्तिकैः निरूप्य इदानीं प्रथमवार्तिकनिराकरणाय पुनः प्रयत्नः क्रियते। तत्र प्रथमवार्तिकं यत् वर्तते संज्ञाधिकारः संज्ञा संप्रत्ययार्थः इति। तत्र वार्तिकाचार्यः प्रथमतः एतत् वार्तिकं प्रथमतः संज्ञाधिकारः कर्तव्यः इत्युक्त्वा अनन्तरं स एव वार्तिकाचार्यः आवश्यकता अस्य एवं संज्ञाधिकारस्य आवश्यकता नास्ति। कुत इति चेत् आचार्याचारात् संज्ञा सिद्धिः इति वदति।
आचार्याचारात् नाम आचार्याणां व्यवहारात् संज्ञा सिद्धिर्भवति। आचार्यः ब्रूते छात्रं प्रति वृद्धिः इति संज्ञावाचकः शब्दः, आदैचः इति संज्ञिनः इति गुरुणा उच्यते चेत् छात्रः तथैव गृह्णाति। एवञ्च आचार्याणां व्यवहारात् परम्परया एते अयं शब्दः वृद्धिशब्दः संज्ञावाचकः इति, आदैच शब्दः संज्ञिनः इति यावन् रूपेण ज्ञायते। एवञ्च संज्ञा संज्ञसन्देहश्च आचार्याचारादेव भवति। तद्यथा लौकिकवैदिकेषु इति उदाहरणम् अपि वार्तिकाचार्येण दीयते। यथा लोके तावत् मातापितरौ पुत्रस्य जातस्य संवृते अवकाशे नाम कुर्वाते देवदत्तः यज्ञदत्तः इति। तत्र केषाञ्चित् बन्धूनां समक्षे यं कञ्चित् पुरोहितम् आहूय तेषां समवधाने मातापितृभ्यां एकं नाम तयोः उत्पन्नस्य बालकस्य क्रियते। तस्मिन् समये ते एव जानन्ति तन्नाम, किन्तु कालक्रमेण बन्धूनां तथा मातापितॄणां तथा अन्येषां च व्यवहारेण तस्य बालकस्य पुनः पुनः आह्वानेन व्यवहारेण अन्येपि ये तत्र नागताः तथा ये बन्धवः ते सर्वेपि जानन्ति अस्य बालकस्य देवदत्तः इति संज्ञा इत्यावन् रूपेण संवृते अवकाशे नाम कुर्वाते। तथापि तयोः व्यवहारात् मातापित्रोः व्यवहारात् तथा तत्र ये आगताः बन्धवः तेषां व्यवहाराच्च अन्येपि जानन्ति इयम् अस्य संज्ञा बालकस्य इति। एवमेव वेदे याज्ञिकाः संज्ञां कुर्वन्ति स्भ्यः यूषः यूपः चशालः इति। तत्र तेषां तत्तत् यागयज्ञादीनां करणसमये एतेषां साधनानां बहु उपयोगिता वर्तते। याज्ञिकाः वर्तन्ते, ते याज्ञिकाः तेषां साधनानां यदा यदा आवश्यकता भवति तदानीं ते व्यवहरन्ति। यूपम् आनय, चशालमानय, स्फ्यमानय, अनेन स्फ्येन एतत् कार्यं करोतु, अनेन यूपेन एतत् कार्यं करोतु इत्यावन् रूपेण तेषां याज्ञिकानां व्यवहारात् तत्र ये ये वर्तन्ते सामान्यजनाः अपि अस्य साधनस्य इयं संज्ञा इत्यावन् रूपेण व्यवहारात् जानन्ति। एवमिहापि बुद्धिरादैचि सूत्रार्थकथनार्थं तत्प्रदेशत्वेन सिचिवृद्धिः परस्मैपदेषु इत्युक्त्वा तदुदाहरणत्वेन अकार्षीत्, अक्षैषीत्, अश्रौषीत् इत्युदाहरन्ति। तत्र अकार्षीत् इत्यत्र कृधातुः, तस्मात् लृङ्लकारः सिच् प्रत्ययः अक्रुसु इति वर्तते। इदानीं सिचवृद्धिः परस्मैपदेषु सूत्रेण कृधातोः ऋकारस्य वृद्धिः प्रवर्तते इत्युक्त्वा सा च वृद्धिः आकारः उरण्डपरः रपरः प्रवर्तते अकार्षीति रूपं भवति इति वदति गुरुः। एवमेव अक्षैषीत् इत्यत्र क्षिक्षये धातुः लुङ्लकारे तत्र सिचि अक्षि स इत्यवस्थायां सिच् प्रत्यय निमित्तीकृत्य अक्षि इत्यत्र यः अन्त्यः इकारः तस्य सिचवृद्धिः परस्मैपदेषु सूत्रेण वृद्धिः ऐकारः भवति इति उपदिशति। एवमेव अश्रौषीद् इत्यत्र सृधातोः उकारस्य अन्त्यस्य औकारः वृद्धिरूपेण तत्र क्रियते। एवञ्च वृद्धिरादैः सूत्रार्थकथनार्थं गुरुः एतानि उदाहरणानि प्रदर्श्य तत्र एकत्र इकारस्य ऐकारः, एकत्र उकारस्य उकारः, एकत्र ऋकारस्य स्थाने आकारः एतान् वर्णान् कृत्वा तानि उदाहरणानि प्रदर्शयति। एवञ्च छात्रेण किं ज्ञायते? वृद्धिः इति शब्देन आकार ऐकार औकाराः ग्राह्याः इत्येवं रूपेण वृद्धिशब्दस्य प्रत्यायकत्वम् आदैचां प्रत्याय्यत्वं च निर्णीय वृद्धिरादै सूत्रस्य संज्ञाबोधकत्वं वृद्धिशब्दस्य च संज्ञात्वं च निर्णयन्ति। तेन यया प्रत्याय्यते सा संज्ञा, ये प्रतीयन्ते ते संज्ञिनः इति ज्ञायते।
యయా ప్రత్యాయతే येन ఉచ్చార్యంతే గృహ్యంతే జ్ఞాయంతే యస్య శబ్దస్య ఉచ్చారణేన ఏ వర్ణాః గ్రాహ్యంతే ते सा संज्ञा भवति। वृद्धिशब्दम् उच्चार्य विधानेन आकार ऐकार औकाराः गृह्यन्ते इति कृत्वा वृद्धिशब्देन आकार ऐकार औकाराः प्रत्यायन्ते ज्ञायन्ते इति हेतोः विधीयन्ते इति हेतोः वृद्धिशब्दः संज्ञा इति ज्ञायते। एवं ये प्रतीयन्ते नाम यस्य श्रवणेन ये वर्णाः तत्र क्रियन्ते सूत्रेण ये वर्णाः विधीयन्ते वृद्धिशब्दस्य श्रवणेन ये वर्णाः विधीयन्ते तेषां वर्णानां संज्ञत्वम् एते वर्णाः संज्ञिनः इति च ज्ञायते। अथ क्रियमाणेऽपि संज्ञाधिकारे संज्ञासंज्ञिनोः असन्देहो वक्तव्यः इति यदुच्यते तदपि न। यतः संज्ञा संज्ञसन्देहश्च इति वार्तिकं। संज्ञासंज्ञिनोः असन्देहोऽपि आचार्यव्यवहारादेव ज्ञायते। अथवा नाम अत्र असन्देहः कथं भवति इति चेत् साक्षात् गुरुः अनेन सूत्रेण अनेन वृद्धिशब्देन एते वर्णाः विधीयन्ते एते वर्णाः अत्र क्रियन्ते इत्येवं रूपेण उदाहरणप्रदर्शनद्वारा छात्रं बोधयति इति हेतोः छात्रस्य सन्देहः न भवति। तस्य किं ज्ञानं भवति? वृद्धिशब्दः संज्ञा, अमुं संज्ञाम् उच्चार्य एते वर्णाः क्रियन्ते इति हेतोः एते वर्णाः संज्ञिनः इति संज्ञासंज्ञसन्देहश्च गुरोः आचार्याणां व्यवहारादेव भवति इति संज्ञासंज्ञसन्देहश्च इति यत् इतः पूर्वं दोषः प्रदर्शितः स च दोषः पुनः आचार्याचारात् निवर्तते इति हेतोः अयमपि दोषः अत्र नास्ति। अथवा अनाकृतिः इति वार्तिकम्। आकृतिः नाम अवयवसन्निवेशः। आकृतिरहिताः संज्ञाः आकृतिमन्तः संज्ञिनः। लोकेऽपि आकृतिमतः मांसपिण्डस्य देवदत्त इति संज्ञा क्रियते। अतः लोके उत्पन्नः यः बालकः वर्तते सः करचरणाद्यवयवोपेतः भवति। तस्य च समीचीने निर्दिष्टे काले संज्ञा क्रियते। एवञ्च तस्य या संज्ञा कृता वर्तते अनन्तरकाले तस्याः संज्ञायाः एव पुनः पुनः आह्वानं भवति। अतः यस्य आकृतिः नास्ति सा संज्ञा भवति। यस्य आकृतिः वर्तते स तु संज्ञी भवति इति लोके व्यवहारः वर्तते एव। प्रकृतेऽपि आकृतिमन्तः वर्णाः वर्तन्ते। आ ऐ औ इति वर्णाः एतान् उद्दिश्य वृद्धि इति संज्ञा विहिता इति हेतोः वृद्धिः इति अनाकृतिः भवति। आकृतिमन्तः तावत् वर्णाः भवन्ति इति लौकिकव्यवहारं पुरस्कृत्य अनाकृतिः संज्ञा भवति, आकृतिमन्तः संज्ञिनः भवन्ति। किञ्च लघ्वर्थं हि संज्ञाकरणम् इत्युच्यते। अतः एकत्वात् वृद्धिरिति संज्ञा आदैचां बहुत्वात् संज्ञत्वं। वृद्धिः इति एकः एव, आदैच् इति बहवः। आकार ऐकार औकाराः त्रयः वर्णाः तत्र निर्दिश्यन्ते आदैच् शब्देन। वृद्धिशब्देन एकः एव निर्दिश्यते। एवञ्च तत्र लघ्वर्थं हि संज्ञाकरणं। बहून् उद्दिश्य एका लघु संज्ञा क्रियते। आ ऐ औ इति त्रीन् वर्णान् उद्दिश्य वृद्धिरिति लघु संज्ञा क्रियते इति हेतोः वृद्धिः इति संज्ञावाचकशब्दः इत्युच्यते। एवं आदैचां बहुत्वात् ते संज्ञिनः इत्यपि निर्देष्टुं शक्यते। किञ्च लिङ्गेन वा इत्यन्यद्वार्तिकम्। कलादिरूपं वर्णदोषं यत्किञ्चित् लिङ्गमासज्य इत्थं लिङ्गा संज्ञा इत्युच्यते। वृद्धिशब्दे च तल्लिङ्गं करिष्यते न आदैच् शब्दे। एवं करणेन महत् लाघवमप्यस्ति। इत्संज्ञा च न वक्तव्या, लोपश्च न वक्तव्यः। यथा धात्वादिपठितेषु ङकारादिष्वनुबन्धेषु कलादिकम् आसङ्ख्यते। ततश्च तेषां संज्ञात्वे सति ङादात्मने पदम् इति करिष्यते। संज्ञाश्च संज्ञिनं प्रत्याय्य
स्वयं निवर्तन्ते इति इत्संज्ञालोपश्च न वक्तव्यो भवतः। एतत् सर्वं वस्तुतः समीचीनमेव भवति, तथापि अपाणिनीयं भवति। एवञ्च कलादिदोषं लिङ्गं तत्तद्वर्णेषु संस्थाप्य एतादृशं लिङ्गं यत्र वर्तते सः संज्ञावाचकशब्दः इति। यस्य तल्लिङ्गं न क्रियते सः संज्ञी इत्यपि कथनेन लाघवं वर्तते, तथापि एतत् सर्वम् अपाणिनीयं भवति। अतः अयमपि प्रयत्नः अत्र वार्यते। एवञ्च वृद्धिशब्दः संज्ञा, आदेशः संज्ञिनः इति बोधयितुं संज्ञाधिकारः कर्तव्यः। इतरथा ह्यसंप्रत्ययः इति पुनः पूर्वपक्षिणा आशङ्किते। सिद्धान्ती एवं वदति, न यथा लोके तथा व्याकरणे। प्रमाणभूतः आचार्यः दर्भपवित्रपाणिः प्राङ्मुखः उपविश्य शुचावकाशे महता प्रयत्नेन सूत्राणि प्रणयति स्म। तत्र अशक्यं वर्णेनाप्यनर्थकेन भवितुं किं पुनर्यता सूत्रेण। अतः वृद्धिशब्दः संज्ञा, आदैच संज्ञिनः इत्येव निर्णीयते। भाष्यकारः तत्र सूत्रकारस्य या सूत्रलेखनसमये यावद् वैशिष्ट्यं वर्तते तत्सर्वम् अत्र निरूपयति। पाणिन्याचार्यः तत्र प्राङ्मुखः उपविश्य दर्भपवित्रपाणिः सूत्राणि प्रणयति स्म। तर्हि तावता प्रयत्नेन निर्मले प्रदेशे उपविश्य महतः शास्त्रस्य लेखनसमये यावद् आवश्यकं तत्सर्वं मनसि निधाय सूत्रप्रणयनं करोति आचार्यः। तर्हि तत्र अशक्यं वर्णेनाप्यनर्थकेन भवितुं, तर्हि एतत् सूत्रं कीदृशं सूत्रम्, अनर्थकं सूत्रं वा इति सन्देहः एव न भवति। अतः तत्र वृद्धिशब्दः संज्ञा, आदैच संज्ञिनः इति तत्र निर्णीयते। यतः अयम् आचार्यः अत्यन्तं प्रमाणभूतः भवति इति हेतोः अत्र अनर्थकेन न केनापि भवितव्यम्। अतः एतत् सूत्रं संज्ञासूत्रम् इति अस्माभिः निर्धार्यते। तर्हि पुनः इयम् आशङ्का जायते, वृद्धिरादैज् इत्येतत् संज्ञाविधायकं शास्त्रमिति, तत्र वृद्धिशब्दः संज्ञाशब्दः, आदैचः इति संज्ञिनः इति कथं निर्णेतुं शक्यते। यतः साध्वनिशासने अस्मिन् व्याकरणशास्त्रे वृद्धिशब्दस्य आदैचशब्दस्य च साधुत्वम् अनेन प्रतिपद्यते इत्यपि वक्तुं शक्यते खलु इति चेत् तथा नास्ति। अनयोः वृद्धिः आदैच् इति पदयोः साधुत्वं पूर्वमेव सम्पादितं। यथा वृद्धु वृद्धौ इति धातोः स्त्रियां क्तिन् इत्यधिकारे क्तिन् प्रत्यये वृद्धिः इति रूपं प्रवर्तते। एवं तपरस्तत्कालस्य आदिरन्त्येन सहेयता इति सूत्रसहकारेण च आदैचोपि साधवः इति निर्धार्यते। एवञ्च वृद्धि आदैच शब्दयोः शास्त्रेणैव साधुत्वं सम्पादितमिति एतौ वृद्धि आदैच शब्दौ संज्ञा संज्ञिनवेव। यतः अनयोः साधुत्वार्थं पृथक् प्रयत्नस्य आवश्यकता नास्ति। तथा शास्त्रेणैव वृद्धिशब्दः क्तिन् प्रत्ययान्तः साधुः, एवम् आदैच शब्दः तत्र तपरस्तत्कालस्य सूत्रेण अयम् दीर्घाकार ऐकार औकार बोधकः भवति इति शब्दः, अयं शब्दः भवति इति तस्यापि साधुत्वं शास्त्रेणैव सम्पादितं वर्तते। अतः एतयोः पुनः साधुत्वसम्पादनार्थं वृद्धिरादैर् सूत्रस्य आवश्यकता नास्ति। अतः वृद्धिरादैर् सूत्रं संज्ञासूत्रमेव भवति इति अस्माभिः वक्तुं शक्यते। पुनः शङ्का जायते, प्रयोगनियमार्थं तर्हि इदं स्यात्। आदैज् वृद्धिरिति प्रयोगो मा भूत्, वृद्धिशब्दात् परे आदैचः प्रयोक्तव्यः इति ज्ञापनार्थं सूत्रमिदं प्रवृत्तम् इति वक्तुं शक्यते इति चेत् तदपि न। यतः नेह प्रयोगनियमः आरभ्यते। यतः संस्कृत्य पदान्युत्सृज्यन्ते तेषां यथेष्टमभिसम्बन्धो भवति। तद्यथा
ఆహారపాత్రం పాత్రమాహర इति। एवञ्च लोके प्रयुक्तानाम् इदम् अनुशासनं भवति इति नानेन सूत्रेण प्रयोगनियमः क्रियते। अतः वृद्धिः आदैच् इत्यपि प्रयोक्तुं शक्यते, आदैच् वृद्धिः इत्यपि प्रयोक्तुं शक्यते, किन्तु वृद्धिरादैच् इत्येव प्रयोगः करणीयः, आदैच् वृद्धिः इति प्रयोगः न करणीयः इत्येवं बोधयितुम् अत्र प्रयोगनियमः भवति खलु इत्यपि वक्तुं न शक्यते। संस्कृते तादृशनियमः कोऽपि नास्ति। अतः अत्र प्रयोगनियमार्थम् एवं सूत्रे एवं रूपेण सूत्रकथनम् इत्यपि नाङ्गीक्रियते। पुनः शङ्का जायते, आदेशास्तर्हि मे स्युः, वृद्धिशब्दस्य आदैचः आदेशाः भवन्ति इति निरूपयितुं शक्यते खलु इति चेत् तदपि न। यतः षष्ठीनिर्दिष्टस्य आदेशाः उच्यन्ते। यत्र यत्र व्याकरणशास्त्रे आदेशः विधीयन्ते तत्र सर्वत्र अपि षष्ठी विभक्तिम् उच्चार्य आदेशः विधीयते। यथा अस्तेर्भूः इति असधातोः स्थाने भू आदेशः विहितः। एवञ्च अस्तेः इति षष्ठी, एवं जराया जरसंज्ञतरस्यां जरायाः जराशब्दस्य स्थाने जरस् आदेशः भवति। एवम् अतो हलादेर्लघोः अतः हलादेः लघोः अतः इति षष्ठी विभक्तिः। एवञ्च यत्र यत्र आदेशाः वक्तव्याः भवन्ति तत्र सर्वत्र अपि षष्ठीं विभक्तिम् निर्दिश्यैव तत्र आदेशाः विधीयन्ते। वृद्धिशब्दस्य आदेशाः आदैचः आदेशाः इति अत्र वक्तुं न शक्यते। यतः तत्र षष्ठीनिर्दिष्टस्य तत्र षष्ठीनिर्दिष्टस्य आदेशाः भवन्ति इति अत्र षष्ठी विभक्तिः न श्रूयते। न चात्र षष्ठीं पश्यामः। वस्तुतः शब्दतः अर्थतश्च स्थान्यर्थाभिधानसमर्थस्यैव आदेशतेति सिद्धान्तात् अर्थप्रत्यायनाय शब्दप्रयोगात् आदैष्ठु षष्ठीनिर्दिष्टस्य स्थानिनः अर्थान् अभिधेयत्वेन स्थान्यादेशभावकल्पनमपि अयुक्तमेव भवति। पुनः शङ्का जायते, आगमास्तर्हि मे स्युः, वृद्धिशब्दस्य आदैचः आगमाः इति चेत् तदपि न। आगमा अपि षष्ठीनिर्दिष्टस्य उच्यन्ते। व्याकरणशास्त्रे त्रिविधाः आगमाः विहिताः, टितः कितः मितः। तत्र आद्यन्तौ टकितौ इति सूत्रेण यः टित् सः आदिः विहितः, यः कित् सः अन्तावयवः विहितः, यः मित् सः अचां मध्ये योऽन्त्यः तस्मात् परः तस्य अवयवः मिदचोऽन्त्यात् परः इति सूत्रेण विहितः। एवञ्च यत्र यत्र आगमाः विधीयन्ते तत्रापि सर्वत्र षष्ठी विभक्त्यैव आगमाः विधीयन्ते। यथा आर्धधातुकस्येड्वलादेः आर्धधातुकस्य इट् वलादेः, आर्धधातुकस्य इति षष्ठी विभक्त्या अत्र टित् आगमः विधीयते। एवमेव कितः मितः अपि षष्ठी विभक्त्या एव एते आगमाः निर्दिश्यन्ते। अतः वृद्धिरादैच् इत्यस्मिन् सूत्रे षष्ठी विभक्तिः नास्ति। अतः आगमबोधकचिह्नं वा टित्वं वा कित्वं वा मित्वं वा न दृश्यते इति अत्र आगमास्तर्हि मे स्युः इत्यपि वक्तुं न शक्यते। एवञ्च एतौ संज्ञासंज्ञिनावेव भवतः। पुनः शङ्का जायते, लोके विशेषणविशेष्ययोः भूयः सामानाधिकरण्यम् एकविभक्तित्वं च दृश्यते। अतः अत्र विशेषणविशेष्यभावः एव भवतु। सामानाधिकरण्यं नाम एकविशेष्यकप्रतीतिजनकत्वं। यथा नीलम् उत्पलम् आनय इत्यत्र नीलम् इति शब्देन उत्पलम् इति शब्देन द्वाभ्यां शब्दाभ्यां भिन्नप्रवृत्तिनिमित्ताभ्याम् एकस्य अधिकरणस्य अभिधेयस्य प्रतिपादनात् विशेषणविशेष्यार्थप्रतिपादनाच्च विशेषणविशेष्यत्वं लोके बोध्यते। तत्र नीलमुत्पलमानय इत्यनेन नीलाभिन्नं यदुत्पलम् इति उत्पलशब्दे नीलशब्दः विशेषणरूपेण अन्वेते अभेदेन। एवञ्च उत्पलमिति विशेष्यं भवति, नीलमिति विशेषणं भवति। तत्र लोके तावत् अभेदेन तत्र व्यवहारः भवति इति हेतोः तत् भूयः सामानाधिकरण्यम् एकविभक्तित्वं च यत्र दृश्यते तत्र विशेषणविशेष्यभावः वर्तते। लोके तु तथैव प्रवर्तते। किन्तु
प्रकृते वृद्धिः आदैचिति शब्दयोः उभयोरपि विशेषणविशेष्यभावः इति वक्तुं न शक्यते। यतः द्वयोरिः प्रतीतपदार्थकयोः लोके विशेषणविशेष्यभावो भवति। न हि वृद्धिशब्दो वा आदैच् शब्दो वा प्रतीतपदार्थकः, न हि अस्य कश्चित् लौकिकोऽर्थः प्रसिद्धः। अतः वृद्धिशब्द आदैशब्दयोः विशेषणविशेष्यभावो न घटते इति संज्ञासंज्ञभाव एव सिद्धः। तत्र वृद्धिशब्दः संज्ञा, आदैशब्दः संज्ञी इत्येव निर्धार्यते। इदानीं पुनः आशङ्क्यते, भवतु वृद्धिशब्द आदैशब्दयोः संज्ञासंज्ञभावः, तथापि सन्देहोऽयं जायते कः संज्ञी का संज्ञा चेति। इति चेत् नास्ति सन्देहस्य अवकाशः। यदल्पाक्षरं सा संज्ञा, यद्गुरु अथवा अधिकाक्षरं स संज्ञी भवति। यतः लघ्वर्थं हि संज्ञाकरणं। लोके यः यः बालकः उत्पन्नः भवति तस्य व्यवहारार्थं लघुसंज्ञा एव क्रियते। यद्यपि बहु अक्षराणि वर्तन्ते चेदपि व्यवहारयोग्यतया अल्पाक्षरमेव भवति। तथापि शास्त्रे अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखमिति कथनेन सूत्रलक्षणेषु अल्पाक्षरत्वमपि एकं प्रसिद्धं लक्षणं भवति इति हेतोः अत्र आदैच् वर्णानां काचित् संज्ञा कर्तव्या चेत् लघ्वक्षरमेव संज्ञा करणीया भवति। अतः यदल्पाक्षरं सा संज्ञा, यद्गुरु अथवा अधिकाक्षरं स संज्ञी भवति। यतः लघ्वर्थं हि संज्ञाकरणं। किंच अनाकृतिः संज्ञा भवति, आकृतिमन्तः संज्ञिनः। लोकेऽपि हि आकृतिमतः मांसपिण्डस्य देवदत्तः इत्यादिकं संज्ञा क्रियते। एवम् अस्मिन् शास्त्रेऽपि ये अधिकवर्णाः वर्तन्ते तेषां तावत् संज्ञित्वं, यः अल्पाक्षरं वर्तते यत् तस्य संज्ञात्वं निर्धारितुं शक्यते। अतएव पाणिन्याचार्येण तत्र तत्र टी घू भा इत्यादि अत्यन्तं लघुभिः वर्णैः अपि संज्ञाः क्रियन्ते। अथवा आवर्तन्यः संज्ञाः भवन्ति, अनावर्तन्यः आवर्तन्यः संज्ञाः भवन्ति। वृद्धिशब्दश्च आवर्तते, नादैच् शब्दः। तद्यथा इतरत्रापि देवदत्तशब्दः आवर्तते न मांसपिण्डः। अस्मिन् शास्त्रेऽपि यत्र यत्र आकार ऐकार औकाराणां विधानं कर्तव्यं भवति तत्र सर्वत्रापि वृद्धिशब्देन ते ते वर्णाः पुनः पुनः तत्र विधीयन्ते। तत्र यथा सिचुवृद्धिः परस्मै पदेषु इति सूत्रेण वृद्धि इति लघु संज्ञया आकार ऐकार औकाराणां विधानं विधीयते क्रियते। एवञ्च बहुवारं यत्र यत्र आवर्तिनी भवति सा संज्ञा भवति। येषां तावत् संज्ञया विधानं भवति ते तावत् संज्ञिनः भवन्ति। एवमेव अथवा पूर्वोच्चारितः संज्ञे भवति, परोच्चारिता संज्ञा भवति। सतो हि कारिणः कार्येण भवितव्यं। तद्यथा अदेङ् गुणः इत्यादौ अत् एङ् अदेङ् अत् एङ् एतान् वर्णान् उद्दिश्य गुणसंज्ञा विधीयते। अतः प्रथमतः संज्ञिनः उद्दिश्य संज्ञाः विधीयन्ते इति कृत्वा प्रथम एते अत्रापि ये प्रथम पूर्वोच्चारितः सः संज्ञे भवति, परोच्चारिता सा संज्ञा भवति। तर्हि इदानीं पुनः आशंका जायते, यदि पूर्वोच्चारितसंज्ञे परोच्चारिता संज्ञा तर्हि वृद्धिरादैचित् सूत्रे व्यत्यासः दृश्यते। अत्र हि संज्ञाशब्दः परः वर्तते, संज्ञे च कथम् इति अत्र पूर्वं संज्ञाशब्दः परः संज्ञे इति कथं समन्वयः। यतः वृद्धिः इति संज्ञावाचकशब्दः, अनन्तरम् आदैच् इति संज्ञिनः, किन्तु पूर्वम् उक्तमस्ति या पूर्वम् उच्यते ते संज्ञिनः, अनन्तरं संज्ञा इत्युच्यते। संज्ञिनः उद्दिश्य संज्ञाविधानं भवति इत्युच्यते, किन्तु अत्र तु व्यत्यासः दृश्यते। अत्र हि संज्ञाशब्दः पूर्वं दृश्यते, परः संज्ञे दृश्यते इति कथं समन्वयः इति चेत् सत्यम्। एतदेकम् आचार्यस्य मङ्गलार्थं दृश्यताम्। माङ्गलिकः आचार्यः महतः शास्त्रौघस्य मङ्गलार्थं वृद्धिशब्दमादितः प्रयुङ्क्ते।
यतः मंगलादीनि शास्त्राणि प्रथन्ते वीरपुरुषकाणि भवन्ति आयुष्मत्पुरुषकाणि च अध्येतारश्च वृद्धियुक्ता यथा स्युः इति अभियुक्तोक्तिमनुसृत्य अत्र शास्त्रस्य प्रारंभे मंगलवाचक वृद्धिशब्दस्य पठनेन अत्र ये पठनार्थ ये पठन्ति ये पठितुम् उद्युक्ताः भवन्ति पठनोत्सुकाः भवन्ति तेषां सर्वेषामपि मङ्गलमेव सर्वदा भवतु इत्येवम् अभिप्रायेण सूत्रकारः प्रथमतः मंगलवाचक वृद्धिशब्दं प्रयुक्तवान्। अतः एतत् स्तोत्रं परित्यज्य अन्यत्र सर्वत्रापि पूर्वोच्चारितः संज्ञी परोच्चारिता संज्ञा प्रवर्तते भवति। यथा अदेङ्गुणः इति अन्यत्र सर्वत्रापि प्रायशः प्रथमतः संज्ञिनः उद्दिश्य अनन्तरं संज्ञावाचकशब्दः प्रवृत्तः वर्तते। किञ्च अथ संज्ञा इति उद्धिरादैति सूत्रात् पूर्वं संज्ञाधिकार निर्देशोऽपि दोषयुक्तः एव भवति। यतः वृद्धिरादैचित् एतत् सूत्रं प्रथमाध्याये प्रथमपादे प्रथमसूत्रं भवति। अस्य सूत्रस्य संज्ञात्व निर्धारणार्थम् अथ संज्ञा इति निर्दिश्यते चेत् यत्र यत्र संज्ञाः वर्तन्ते तावत्पर्यन्तम् अथ संज्ञा इति एवं अधिकारः वक्तव्यः भवति। अष्टमे आह्निके तस्य परमाम्रेडितम् इति सूत्रेण आम्रेडितसंज्ञा विधीयते। वृद्धिरादैः सूत्रं प्रथमाध्याये वर्तते, तस्य परमाम्रेडितम् सूत्रम् अष्टमाध्याये वर्तते। तावत्पर्यन्तम् अथ संज्ञा इत्यस्य अधिकारत्वम् असम्बद्धं बहुसूत्रव्यवायात् अशक्यमपि भवति। किञ्च क्रियमाणोऽप्ययं यत्नः निष्फलत्वात् अनुचितः। अथ संज्ञा इति संज्ञाधिकारः अनावश्यकश्च अस्थाने अयं यत्नः क्रियते। न हि इदं लोकाद्भिद्यते, यदि इदं लोकाद्भिद्येत तर्हि ततो यत्नार्हं स्यात्। तद्यथा अगोज्ञाय कश्चित् गां सक्थानि कर्णे वा गृहीत्वा उपदिशति अयं गौरिति न चास्मै आचष्टे इयमस्य संज्ञेति भवति च अस्य सम्प्रत्ययः। यदि तत्र पूर्वैः संज्ञासंज्ञभावरूपः अभिसम्बन्धः क्रियते अतः ज्ञातुं शक्यते इत्युच्यते तर्हि इहाप्याचार्यैः अभिसम्बन्धः कृतः एव। अथ यस्मै तर्हि सम्प्रत्युपदिशति आचार्यः तस्य अकृतः इति चेत् कथं तेन प्रतिपत्तिं शक्यः इति पृच्छ्यते। लोकेऽपि यस्मै गां सम्प्रत्युपदिशति तस्याप्यकृत एव अनुमानादिना ज्ञायते इति प्रकृते अथ संज्ञा इति संज्ञाधिकार अभावेपि गुरूपदेशादिना व्यवहारेण वृद्धिशब्दः संज्ञा आदौ च संज्ञिनः इति ज्ञातुं शक्यते। अतः संज्ञाधिकारः अनावश्यकः इति अत्र सिद्धान्तः क्रियते।